ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿರಿ ಹಂಗೆ ಶೇರ್ ಮಾಡಿರಿ ಲೈಕ್ ಮಾಡಿರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ನೋಟಿಫಿಕೇಷನ್ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪಿದ ಕ್ಲಿಕ್ ಮಾಡಿರಿ ीमहि गुणशरीराय गुणवन्दिताय गुणेशानाय धीमहि कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय गणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि े मबानिदा बबानि दा जाने जाने प मनि ब मरे मरे पमनि ब मरे मरे जग गान चतुराय गान प्राणाय गानान्तरात्मने त्सुकाय गानमन्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलस्थायि गुरुविक्रमाय गुहप्रवराय गुरवे गुणगुरवेः साराय गीत तत्त्वाय गीतगोत्राय धीमहि गूढगुल्फाय गन्धभक्ताय गोजयबलाय धीमहि गुणाधीताय गुणाधीनाय गुणप्रवेशाय धीमहे एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय गणनान्त्वगणपति गृह्हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आ न शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यञ्च हिरण्ययेन mm. स वितारथेदेवो याति भुवन विपश्यन् अग्निन्दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रियतो यञ्जियम् भागमेतुरायस्पोषाय जमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव वाजस्य सङ्गते अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीला एकपदी द्विपदी स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरनिवेशनी यच्छ नः शर्म सप्रथा आह क्षेत्रस्य पतिनाभयगुम् पोषयित्वा पोषयित्मास नो दृषे ओ अधिदेवता अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु जेथामयम् च पुनः कण्वागस्त्वा पितरम् युवानमन्वा तागुंसेत्वयितम् तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधा निदधे पदम् समूढमस्य पागुम् सुरे विष्णो विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रेष्ठो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासु चित्रम् इन्द्रमरुत्व इह पाहि सो अपि बस्तु तस्य तव प्रणीति तव शूरशर्मन्नावि वासन्ति कवयः सु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विशीमतः सुरुचो वेन आवहा स उपमा अस्य मिष्ठा सतश्च यो विवहा अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भाणवे भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी बासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जने एभ्यः अस्माकमस्तु केवलः प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओ प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूति सदा वृधः mm. सखा कया, mm. कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमे दसनन्मातरम् पुनः mm. पितरम् च प्रयन् प्रयान्सुवः यत्ते देवे निरृतिरबबन्धदामग्रीवास्वविचक्यम् इदम् ते तद्विश्याम्यायुषो नमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवता प्रत्यधिदेवता सहिताय राघवे नमः केतुम् के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् मयिषो मृगाणाम् श्येनो गृधिरा नागस्वधितिर्वनानागुंसोमः पवित्रमत्येति रेभन्ने स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् व्रयिम् पूर्वीरम् ब्रहन्तम् चन्द्रचन्द्राभिर्गृणते युवस्व ओ प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः